નમસ્કાર. આજે હું શાસ્ત્રીય સંસ્કૃત વિષયના પ્રાયોગિક કાર્યમાં એક પંચતંત્રની વાર્તાનું વાંચન કરવા જઈ રહી છું. વિભાગ બી, પ્રવૃત્તિ નંબર 2.1. મૂર્ખમ ઉદ્દેશ્ય ઉપદેશઃ. કાશ્ચન પર્વતઃ આસીત. તત્ર બહવઃ વાનરાः વસતિ સ્મ. કદાચિત હેમંતસમયः સમાપ્તઃ. સર્વત્ર વાતાવરણે અત્યન્तं શૈત્યम् આસીत्. હિમપાતः अपि भवति स्म. एतादृशं दुरस्यं शैत्यं सोढुम् अशक्ताः वानराः कम्पते स्म. एकदा कश्चित् वानरः कुतश्चित् कानिश्चित् गुज्जाफलानि आनीतवान्. तानि गुज्जाफलानि अग्निकणसदृशानि आसन्. अतः एतः वानराः चिन्तितवन्तः एतान् अग्निकणान् मध्ये स्थापयित्वा परितः शुष्काणि पर्णानि स्थापयित्वा फुत्कारं कुर्मः चेत् अग्निः उत्पद्यते. तेन वयं शैत्यपीडाः दूरीकर्तुं शक्नुमः इति. एवं चिन्तयित्वा ते गुज्जाफलानि मध्ये स्थापयित्वा परितः पर्णानि स्थापयितवन्तः. फुत्कारं कर्तुम् आरब्धवन्तः, परन्तु महता प्रयत्नेन अपि अग्निः न उत्पन्नः. शुचिमुखः नाम पक्षी एतत् सर्वे पश्यन् आसीत्. वानराणां वृथाप्रयासं दृष्ट्वा सः उक्तवान्, भोः मूर्खाः, एते अग्निकणाः न, अपि तु एतानि गुज्जाफलानि. भवन्तः किमर्थं व्यर्थश्रमम् अनुभवन्ति? कुत्रापि गृहाय निर्वातप्रदेशे अस्ति वा इति अन्विष्यन्तु. तत्र गत्वा तिष्ठन्तु इति. तेषु एकः वृद्धः वानरः आसीत्. सः शुचिमुखम् उक्तवान्, अरे मूर्ख, किं कारणीयं किं न कारणीयम् इति वयं सम्यक् जानीमः. भवतः उपदेशः न उपेक्षितः. शयनेन इति गच्छतु इति. परन्तु शुचिमुखः तस्य वाक्यम् अनादत्य पुनः, किमर्थं वृद्धाश्रमम् अनुभवन्ति भवन्तः इति वक्तुम् आरब्धवान्. शुचिमुखस्य उपदेशेन कुपितः कश्चन वानरः तं पक्षिणः गृहीत्वा शिलातले घटितवान्. तेन घट्टेन शुचिमुखः मृतः. अतः मूर्खम् उद्देश्य उपदेशः अस्माकं विनाशाय एव भवति. धन्यवाद.